ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। निधाय हृदय विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य परिपत्तिगिरां गुरुं टीकां विषुहितां कुरुवे तर्कसङ्ग्रहदीपिकाम्। तर्हि एतावत्पर्यन्तं लक्ष्यतावच्छेदकसमनीतत्वं नाम असाधारणत्वं तदेव लक्षणम् इति जातम्। उक्तं यत् प्रत्येकमपि लक्षणं लक्ष्यतावच्छेदकसमनीतं भवेत्। व्यावर्तकत्वं नाम व्यावृत्तिः लक्षणस्य प्रयोजनमित्यतः व्यावर्तकत्वम् इतरभेदानुमापकत्वम् इतरभेदविधेयक अनुमितिजनकत्वं च लक्षणस्य भवेत् इति आगतम्। इदानीं किमर्थमिदं द्वयमपेक्षते इति चेत् तत्र इदानीं यदि लक्ष्यतावच्छेदकसमनीयतत्वं लक्षणम् इति उच्यते इदानीम् अभिधेयत्वम् अस्ति। अभिधेयत्वं कुत्रापि नास्ति इति वक्तुं शक्यते वा? नास्ति। अतः इदानीं यत्र यत्र गोत्वं तत्र अभिधेयत्वम् अस्ति। अस्ति वा न वा? अस्ति। एवमेव यद्यपि यत्र यत्र अभिधेयत्वं तत्र गोत्वम् इति नास्ति, यतः अभिधेयत्वं महिष्यादवोऽप्यस्ति तत्र गोत्वं नास्ति, तथापि व्याप्यत्वं द्विविधम् उच्यते। एकं तु तदभाववदवृत्तित्वं, यत्र गोत्वं नास्ति नाम वह्निधूमस्थले स्वीकुर्मश्चेत् वन्यभाववदवृत्तित्वं व्याप्यत्वम् इति वक्तुं शक्यते। किन्तु अभिधेयत्वप्रमेयत्वयोर्मध्येपि व्याप्तिरस्ति वा न वा? व्याप्यव्यापकभावः अस्ति। एवं खलु? तर्हि तत्र अभिधेयत्वाभाववदवृत्तित्वरूपं व्याप्यत्वम् इति वक्तुं नैव शक्यते। किमर्थम्? अभिधेयत्वाभावस्य अप्रसिद्धेः। अतः तत्र किं क्रियते इत्युक्तौ स्वव्यापक तत्कत्वं रूपं स्वव्यापक तत्कत्वं व्याप्यत्वम् इति नूतनं व्याप्यत्वं किञ्चित् उच्यते। किमस्ति? स्वव्यापक तत्कत्वं। स्वशब्देन व्याप्यं यत् तत् स्वीकर्तव्यं। यथा धूमं स्वीकुर्मश्चेत् धूमे वह्निव्याप्यत्वं किं रूपम् इत्युक्तौ एकं समाधानं भवति वह्न्यभाववद् अवृत्तित्वम् इति। तद्वदेव द्वितीयं भवति धूमव्यापक नाम स्वव्यापक तत्कत्वं स्वव्यापक वह्निकत्वं नाम वह्निसम्बद्धत्वं नाम स्वव्यापक सामानाधिकरण्यम् इत्यर्थः। स्वव्यापक सामानाधिकरण्यम् इयमेव खलु व्याप्तिर्नाम सिद्धान्तव्याप्तिः इयमेव भवति। व्याप्तिरस्ति चेत् तद्व्याप्यं। तर्हि स्वव्यापक तत्कत्वम् इति किञ्चित् व्याप्यत्वम् उच्यते। तर्हि एवं स्वीकुर्मश्चेत् गोत्वव्यापकम् अभिधेयत्वं भवति। अभिधेयत्वसामानाधिकरण्यं गोत्वे अस्ति। गोत्वाधिकरणे गवि अगोत्वम् अस्ति इत्यतः अभिधेयत्वाधिकरणे गवि गोत्वम् अस्ति। तर्हि अभिधेयत्वे सर्वविध लक्ष्यतावच्छेदकसमनीयतत्वम् अस्ति इति आगतम्। सर्वविध लक्ष्यतावच्छेदकसमनीयतत्वम् अस्ति इत्यतः लक्ष्यतावच्छेदकसमनीयतत्वम् इदम् अभिधेयत्वे आगतम्। एवमेव किन्तु तत्र व्यावर्तकत्वं नास्ति। व्यावर्तकत्वं नाम किमित्युक्तम्? इतरभेदविधेयक अनुमापकत्वं। तर्हि अभिधेयत्वं यदि गोः लक्षणं स्यात् तर्हि किं भवेत्? गौः गवेत् श्वेतरभिन्ना अभिधेयत्वात् इति वक्तव्यम्। इदं सम्भवति वा? कुतः? अभिधेयत्वं महिष्यादवपि वर्तते। तर्हि तत्र इदं साध्याभाववद् वृत्तित्वरूप व्यभिचारः। गवेतरभेदभावः महिष्यादौ अस्ति। गवेतरत्वस्वरूपः नाम गोभेदरूपः साध्याभावः तदधिकरणं महिषी तत्रापि अभिधेयत्वमस्ति इत्यतः तत्र व्यावर्तकत्वं नाम व्यभिचाररूपदोषत्वात् तत्र व्यावर्तकत्वं नास्ति।
अतः व्यावृत्तिः लक्षणस्य प्रयोजनं नाम व्यावर्तकं लक्षणमिति किमर्थम् इति चेत् एतदर्थं नाम यद्यपि तत्र लक्षणस्य लक्षणं स्यात् परं तद् व्यावर्तकं वा न वा इति द्रष्टुम् इदं परीक्षा। अपरमस्ति गवेतरभेदः इत्येव गोः लक्षणं गवेतरभेदः इति किं गोः लक्षणं गवेतरभेदः। इदानीं लक्ष्यतावच्छेदकं गोत्वं यत्र यत्र गोत्वं तत्र गवेतरभेदः अस्ति वा न वा? अस्ति। यत्र यत्र गवेतरभेदः तत्र गोत्वमस्ति वा न वा? अस्ति। अस्ति। तर्हि किं जातं लक्ष्यतावच्छेदकसमनीयतत्त्वं कुत्र आगतं? व्यावृत्तौ आगतं। व्यावृत्तिः इत्युच्यते। गवेतरभेदः नाम यद्यद् लक्ष्यं भवति तदितरभेदः इत्यर्थः। यद्यद् लक्ष्यं तदितरभेदः यदस्ति तस्मिन् तादृश इतरभेदे व्यावृत्तिरूपे लक्ष्यतावच्छेदकसमनीयतत्त्वम् अस्ति। इत्यतः लक्षणस्य अतिव्याप्तिः लक्षणमस्ति किन्तु तत् व्यावर्तकं न भवति पुनः। किमर्थं? गौः गवेतरभिन्ना गवेतरभेदात्। व्यावर्तकत्वं यदि वक्तव्यं तर्हि अनुमानप्रयोगः खलु वक्तव्यः। तर्हि किं जातं? गौः गवेतरभिन्ना गवेतरभेदात् इति वक्तव्यं। तर्हि किं जातं? साध्यं हेतुश्च एकः एव। साध्यं हेतुः एकः एव। तर्हि एकश्चेत् तत्र कः क्लेशः? परामर्शः कथं भवेत् तत्र? साध्यव्याप्य हेतुमान् पक्षः इति परामर्शः कथं भवेत्? तर्हि गवेतरभेदव्याप्य गवेतरभेदवान् गौः गौः इति भवेत्। तर्हि किं जातं? पक्षधर्मताज्ञानमेव अनुमित्यात्मकं जातं खलु। पक्षधर्मताज्ञानमेव किं जातम् इदानीं? हेतुमान् पक्षः इति साध्यवान् पक्षः हेतुमान् पक्षः इत्यनयोर्मध्ये कः भेदः? नास्ति, किमपि नास्ति। तर्हि अनुमित्युत्पत्तेः प्रागेव तत्र साध्यसिद्धिर्जाता। इयमेव साध्यसिद्धिः। यदि साध्यसिद्धिः नाम साध्यं पूर्वमेव अनुमितेः प्राक् निश्चितं चेत् तत्र पुनः अनुमितिर्भवति वा? न भवति। इति कृत्वा सिद्धिरूपप्रतिबन्धकसत्त्वादेव तत्र अनुमितिर्न भवति इत्यतः तस्य किं जातं? व्यावर्तकत्वं नास्ति। अतः किं जातं? यदि लक्ष्यतावच्छेदकसमनीयतत्त्वं लक्षणलक्षणमित्युच्यते व्यावर्तकमेव लक्षणं चेत् कुत्र कुत्राति व्याप्तिः? व्यावृत्तौ अभिधेयत्वादौ च नाम केवलान्वयि धर्मेषु अभिधेयत्वादि आदिधर्मेण आदिशब्देन प्रमेयत्वम् इत्यादिकमपि ग्रहीतुं शक्यते इति एतेषु अतिव्याप्तिः स्यात्। किमर्थम् अतिव्याप्तिः? अलक्ष्यत्वं खलु वक्तव्यं तेषां। लक्ष्यत्वं नाम लक्षणलक्षणस्य लक्ष्यं कुतो न भवति इत्युक्तौ तत्र व्यावर्तकस्यैव लक्षणत्वे। अतः उक्तं तत्र व्यावर्तकस्यैव लक्षणत्वे व्यावृत्त्यभिधेयत्वादौ चातिव्याप्तिः। अतः अतिव्याप्तिवारणाय तद्भिन्नत्वं धर्मविशेषणं देयम्। तर्हि किं जातं? व्यावर्तकस्यैव लक्षणत्वे नाम व्यावर्तकमेव लक्षणलक्षणस्य लक्ष्यं। किं? व्यावर्तकमेव लक्षणलक्षणस्य लक्ष्यम् इति यदि स्वीक्रियते तर्हि किं जातम्? इदानीं व्यावर्तकत्वं यत्र नास्ति अभिधेयत्वादौ एवं व्यावृत्तौ च तत्रापि लक्षणलक्षणमस्ति इत्यतः तत्र अतिव्याप्तिः स्यात्। अलक्ष्ये लक्षणसत्त्वात् अतिव्याप्तिः। अतः तद्वारणाय किं निवेशनीयं? तद्भिन्नत्वं व्यावृत्तिभिन्नत्वम् अभिधेयत्वादिभिन्नत्वं च निवेशनीयम्। अवगतम्? इदं किञ्चित् क्लिष्टम् अवश्यं क्लिष्टं भवति। अतः इदानीम् एतावदेव भवतु पङ्क्तिः। अस्याः पङ्क्तेः यः अर्थः उक्तः किं? तद्भिन्नत्वम् इत्यत्र व्यावृत्तिभिन्नत्वम् अभिधेयत्वादिभिन्नत्वं च निवेशनीयम्। तर्हि अत्र किं किं ज्ञातव्यम्? आदौ लक्ष्यतावच्छेदकसमनीयतत्त्वम् अभिधेयत्वे कथमस्ति? किमर्थम्? अभिधेयत्वे लक्ष्यतावच्छेदकव्याप्यत्वं लक्ष्यतावच्छेदकाभाववदवृत्तित्वरूपं न सम्भवति। अतः तत्र स्वव्यापकतत्कत्वरूपं व्याप्यत्वं वक्तव्यम् इति एकः अंशः चिन्तनीयः। द्वितीयं व्यावृत्तौ
किम् अनन्तरम् अविधेयत्वे व्यभिचारः कथम् इतरभेदानुमितौ व्यभिचारः कथम् एवमेव व्यावृत्तौ चेत् तत्र व्यभिचारः नास्ति अन्यः दोषः अस्ति तत् कथम् परामर्शदशायामेव साध्यसिद्धिर्भवति इत्यतः तदुत्तरम् अनुमतिर्न जायते इत्यतः तत्र तेन व्यावर्तकत्वं नैव सिद्ध्यति इति अयं तत्र विषयः तर्हि इदं द्वयम् अनन्तरं तद्वारणार्थं किं क्रियते तद्भिन्नत्वम् इति विशेषणं दीयते इति अंशः अत्र अस्ति तर्हि व्याप्तिः लक्षणस्य प्रयोजनम् इति पक्षः नाम पक्षः नाम कः अभिप्रायः व्यावृत्तिरेव लक्षणस्य प्रयोजनं लक्षणस्य प्रयोजनं किं व्यावृत्तिरेव तर्हि द्वितीयः पक्षः अस्ति वा इत्युक्तौ अस्ति व्यवहारपक्षः इति व्यवहारः नाम किं केवलं पृथिवी इति व्यवहर्तुं किमपि अपेक्षते नाम किम् आदृत्य इयं पृथिवी इत्युच्यते गन्धवत्वमादाय उच्यते इत्यतः लक्षणस्य प्रयोजनं न केवलं तदितरभिन्नतया ज्ञानं नाम पृथिव्याः लक्षणं गन्धवत्वम् इत्युच्यते चेत् पृथिवी जलादिभिन्ना इति ज्ञातुमेव न अपि तु इयं पृथिवी इति शब्दप्रयोगं कर्तुमपि यत्र यत्र गन्धवत्वं तत्र सर्वत्रापि पृथिवीत्वविशिष्टशब्दप्रयोगस्य करणं पृथिवी इति व्यवहारः अपि तत्र प्रयोजनम् इत्यतः तत्र इत्यपि यदि प्रयोजनं स्यात् नाम केवलं व्यावृत्तिः एव न अपि तु व्यवहारोऽपि प्रयोजनं यदि स्यात् तर्हि किं पूर्वोक्त क्लेशः नास्ति किमर्थं व्यावर्तकमिव व्यवहारजनकमपि लक्षणस्य लक्ष्यम् व्यावर्तकधर्मः एव न व्यवहारजनकोऽपि धर्मः लक्षणं भवितुमर्हति इत्यर्थः आगच्छति तर्हि गवेतरभेदः पृथिवी का इत्युक्तौ पृथिवीतरभिन्ना इत्युच्यते चेदपि यद्यद् पृथिवीतरभिन्नं सा सर्वापि पृथिवी इति अस्माभिः तत्र पृथिवीशब्दप्रयोगः सम्भवति इत्यतः पुनः तत्र अतिव्याप्तिर्नास्ति एवं यद्यत् किम् अभिधेयं नाम यद्यदभिधेय या पृथिवी सा सर्वाप्यभिधेया तत्रापि क्लेशः नास्ति अतः पुनः तद्भिन्नत्वम् इति दलं नैव नाम तत्र व्यावर्तकत्वम् अवेश्यं भवेदेव इति न नियमः नाम इतरभेदानुमितिं जनयेदेव इति न नियमः तत्र केवलं व्यवहारोऽपि भवति चेदप्यलम् इति चेत् तर्हि तत् न निवेशनीयं व्यवहारस्यापि लक्षणप्रयोजनत्वे न देयं व्यावृत्तेरपि व्यवहारसाधकत्वात् व्यावृत्तिः नाम किम् इतरभेदः पृथिवीतरभेदः पृथिवी नाम का पृथिवीतरभिन्ना पृथिवीतरभिन्ना इत्युच्यते चेदपि भवतु यद्यत् या पृथिवीतरभिन्ना सा सर्वापि पृथिवीशब्दवाच्या भवितुमर्हति अतः तत्र कोऽपि क्लेशः इत्यतः व्यवहारोऽपि यदि लक्षणं स्यात् लक्षणप्रयोजनं स्यात् तर्हि किं व्यावृत्तिभिन्नत्वम् अभिधेयत्वादिभिन्नत्वं च तत्र न निवेशनीयम् इति एतावता लक्षणम् अत्र समाप्तम् इदं केवलं तूष्णीम् अत्र वस्तुगत्या सर्वं पठनीयम् इति अस्ति तत्सर्वं व्याख्याने अस्ति किन्तु इदानीम् इदं यदि मनसि गच्छति तर्हि यदा यदा लक्षणमिति आगच्छति तत्र सर्वत्रापि लक्ष्यतावच्छेदकसमनीयतत्वं पुनः अनुमानप्रयोगः सर्वं तत्र स्मर्तव्यम् इदं सर्वं मनसि आगच्छेत् तदानीमेव इदम् अन्तः सम्यक् गच्छति अन्यथा क्लेशः भवेत् सर्वदा तर्हि पुनः विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य गिरां गुरुं टीकां शिशितां कुर्वे तर्कसङ्ग्रहदीपिकाम्